सुप्रजा दत्ता पूर्वा सन्ध्या प्रवर्तते श्रीपादवल्लभरूपा कर्तव्यं दैवमान्निकम् उत्तिष्ठोत्तिष्ठ श्रीपादा उत्तिष्ठ जटाधरा उत्तिष्ठ त्रिगुणस्वरूपा त्रैलोक्यं मङ्गलं कुरु त्वं समस्तजगताम् अज्ञानतिमिरभास्करा यज्ञोपवीतधर मनोहर दिव्यमूर्ते जगद्गुरुः सन्तादिप्रियदानशीले श्री दत्तराजदयिते तव सुप्रभातम् अत्रिनन्दना श्रीपादवल्लभ नृसिंह सरस्वते समस्तभक्तजनां कलियुगात् रक्षिते गन्धर्वपुरवासिते दयानिधे अनसूयात्रेयसुतदत्तनाम प्रथमम् पुनरपि पिठापुरात् श्रीपादवल्लभम् कारञ्जदेशे नृसिंहनामम् अनन्तरम् श्री दत्तराजदयिते तव सुप्रभातम् तव निद्रास्थानमाहुर्पुण्यभूमिः जपमाग्रयन्तं काशीपुरतीर्थक्षेत्रे त्वं कोल्हापुरात् भिक्षुवेषधारिणे श्री दत्तराजदयिते तव सुप्रभातम् त्रिगुणात्मकरूपधरिते तव दिव्यदर्शनम् शङ्खचक्रगदाहस्ते भक्तादिरक्षणम् विषसर्पकण्ठे मृगचर्मधारिणम् श्री दत्तराजदयिते तव सुप्रभातम् सन्तावतारधर निजस्वरूपदर्शनम् भस्माङ्कितदेहं मुखं तेजायमानम् प्रियश्वानेन कामधेनुसहितम् श्री दत्तराजदयिते तव सुप्रभातम् भीमा अमरजा पावनसङ्गमस्थाने पद्ममुद्राङ्कित औदुम्बरवृक्षमूले आसन्न असते गुरुदिगम्बरावतारे श्री दत्तराजदयिते तव सुप्रभातम् समस्तभक्तजनानां श्रीगुरुराजरक्षिते समस्तकष्टानां परिपूर्णपरिहारिते समस्तपापानां निर्मूलनिवारिते श्री दत्तराजदयिते तव सुप्रभातम् गुरुपादुकानां मम सर्वस्वम् अर्पितम् गुरुगुणं गुरुपादुकनिर्गुणदर्शिते सकलभक्तजनानां सन्मार्गदविते श्री दत्तराजदयिते तव सुप्रभातम् वन्दे वन्दे श्रीगुरुचरितं बुद्धिसमृद्धिमुक्तिदायकम् कथनं श्रवणं सर्वपापविमोचनम् सन्तोषकारणं ज्ञानविज्ञानदायकम् श्री
दत्तराजदयिते तव सुप्रभातम्। गुरुनाममन्त्रं सर्वाभीष्टदायकम् सर्वमङ्गलकरं सर्वदुःखनिवारणम् दत्तनामस्मरणं जराजन्मचक्रविनाशकम्। श्री दत्तराजदयिते तव सुप्रभातम्। अद्भुतानन्दभरितं दत्तप्रत्यक्षकारकम् ब्रह्मा विष्णु महेश्वर ऐक्यरूपम् ध्यानं गुरुचरणं मन्त्रं श्रीगुरुनामम्। श्री दत्तराजदयिते तव सुप्रभातम्। अक्कल्कोटे श्रीसमर्थरूपधारिणम् सायिरूपेण शिरडी भूमिपावनम् कलियुगानां त्वम् अवतारं निरन्तरम्। श्री दत्तराजदयिते तव सुप्रभातम्। अनन्तं तव चरितम् अगाधं तव लीलामृतम् अद्भुतं तव रूपं तेजं तव कमललोचने उत्तमं तव मार्गं श्रेष्ठं तव नाममन्त्रम्। श्री दत्तराजदयिते तव सुप्रभातम्। कर्पूरकान्तिदेहाय दत्तात्रेय नमोऽस्तु ते। स्थितिवुत्पत्तिप्रलयं त्वं त्रिगुणगुणसङ्गमम् प्रभाते तव दर्शनं भवभावादितारणम्। श्री दत्तराजदयिते तव सुप्रभातम्। दिनं सुदिनं तव नामस्मरणानन्तरं दत्तात्रेयनामं लोकपरलोकपावनम् सुदिनारम्भं करिष्यामि बुद्धिं समृद्धिं देहि मे। श्री दत्तराजदयिते तव सुप्रभातम्। इति श्री दत्तात्रेय सुप्रभातम्।